भवति भारत। अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे। जातस्य हि ध्रुवो मृत्यु ध्रुवं जन्म मृतस्य च तस्मात् परिहार्येथे न त्वं शोचितुमर्हसि। कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भुर्मा ते सद्गोष्ठव कर्मणि। राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षावगमं धम्यं सुसुखं कर्तुम् अव्ययम्। चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगमुपाश्रित्य मच्चित्तः सततं भव। मनुष्याणां सहस्रेषु कश्चिद् ददति सिद्धये यततामपि सिद्धानां कश्चिन्मा वेति तत्त्वतः कश्चिन्मा वेति तत्त्वतः कश्चिन्मा वेति तत्त्वतः।